कपालन्निः एकादशकपालमित्येकादश कपालम् निर्वपेद वपेन्मारुतम् मारुतम् सप्तकपालम् सप्तकपालम् ग्रामकामः सप्तकपालमिति सप्तकपालम् ग्रामकाम इन्द्रम् ग्रामकाम इति ग्रामकामः इन्द्रम् चैव एव मरुतः मरुतश्च स्वेन स्वेन भागधेयेन भागधेयेनोपभागधेयेनेति भागधेयेन उपधावति धावति ते त एवास्मै अस्मै सजातान् सजातानिति सजातान् प्रयच्छन्ति यच्छन्ति ग्रामी ग्राम्येव एव भवति भवत्याहवनीये आहवनीय ऐन्द्रम् आहवनीय इत्याहवनीये ऐन्द्रमधिश्रयति श्रयति गार्हपत्ये गार्हपत्ये मारुतम् गार्हपत्य इति गार्हपत्ये मारुतम् पापवस्य सस्य विधृत्यै पापवस्य सस्येति पापवस्य सस्य विधृत्यै सप्तकपालः विधृत्या इति विधृत्यै सप्तकपालो मारुतः सप्तकपाल इति सप्तकपालः मारुतो भवति भवति सप्तगणाः सप्तगणा वै सप्तगणा इति सप्तगणाः वै मरुतः मरुतो गणशः गणश एव गणश इति गणशः एवास्मै अस्मै सजातारे सजातानव सजातानिति सजातारे अवरुन्धे रुन्धे नोच्यमाने अनोच्यमान अनोच्यमान इत्यनोच्यमाने आसादयति सादयति विषम् विषमेव एवास्मै अस्मा अनुवर्त्मानं करोति अनुवर्त्मानमित्यनुवर्त्मानं करोत्येतामेव एवनिः निर्वपेद वपेद्यः यः कामयेत कामयेत क्षत्राय च विषे च समदम् दद्याम् समदमिति समदम् दद्यामिति ऐन्द्रस्यावद्यन् ब्रूयात् अवद्यन्नित्यवद्यन् ब्रूयादिन्द्राय इन्द्रायानो अनुब्रूहि ब्रूहीति इत्याश्राव्य
मरुतः मरुतो यश यजेति इति मारुतस्यावद्यन् अवद्यन् ब्रूयात् अवद्यन्नित्यवद्यन् ब्रूयान्मरुद्भ्यः मरुद्भ्यो नो मरुद्भ्य इति मरुद्भ्यः अनुब्रूहि ब्रूहीति इत्याश्राव्य आश्राव्य ब्रूयात् आश्राव्येत्याश्राव्य ब्रूयादिन्द्रम् इन्द्रं यजेति इति स्व एव एवैभ्यः एभ्यो भागधेये समदम् भागधेय इति भागधेये समदम् दधाति समदमिति समदम् दधाति वितृगुंहाणास्तिष्ठन्ति वितृगुंहाणा इति वितृगुंहाणाः तिष्ठन्त्येतामेव निः निर्वपेद्यः यः कामयेत कल्पेरन्निति यथा देवतमभदाय यथा देवतमिति यथा देवतम् अवदाय यथा देवतम् अवदायेत्यवदाय यथा देवतं यजेत् यथा देवतमिति यथा देवतम् यजेद्भागधेयेन भागधेयेनैव भागधेयेनेति भागधेयेन एनान् यथा यथं कल्पयति यथा यथमिति यथा यथं कल्पयति कल्पन्ते कल्पन्त ऐन्द्रमेकादशकपालम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् निर्वपेत् वैश्वदेवम् द्वादशकपालम् वैश्वदेवमिति वैश्वदेवम् द्वादशकपालम् ग्रामकामः द्वादशकपालमिति द्वादशकपालम् ग्रामकाम इन्द्रम् ग्रामकाम इति ग्रामकामः इन्द्रम् चैव एव विश्वागश्च च देवान् स्वेन भागधेयेनेति भागधेयेन उपधावति धावति ते त एवास्मै सजातानिति सजातान् प्रयच्छन्ति यच्छन्ति ग्राम्येव भवत्यैन्द्रस्य अवदाय वैश्वदेवस्य अवदायेत्यवदाय वैश्वदेवस्येति वैश्वदेवस्य
उपपद्येत यथा अथैन्द्रस्य ऐन्द्रस्योपरिष्टात् उपरिष्टादिन्द्रियेण इन्द्रियेणैव एवास्मै अस्मा उभयतः सजातान् परि सजातानिति सजातान् परिगृह्णाति गृह्णात्युपाधाय पूर्वयम् वासः उपाधाय पूर्वयमित्युपाधाय पूर्वयम् वासो दक्षिणा सजातानामुपहित्यै सजातानामिति सजातानाम् उपहित्यै प्रश्नयै उपहित्या इत्युपहित्यै प्रश्नयै दुग्धे प्रय्यङ्गमम् चरन्निः निर्वपेद्वपेन्मरुद्भ्यः मरुद्भ्यो ग्रामकामः मरुद्भ्य इति मरुदेभ्यः ग्रामकामः प्रश्नयै ग्रामकाम इति ग्रामकामः प्रश्नयै वै पयसः पयसो मरुतः मरुतो जाताः प्रश्नयै प्रियङ्गवः प्रियङ्गवो मारुताः खलु वै देवतया सजाता मरुतः सजाता इति सजाताः मरुत एव स्वेन भागधेयेनेति भागधेयेन उपधावति धावति ते त एवास्मै सजातान् सजातानिति सजातान् प्रयच्छन्ति यच्छन्ति ग्राम्येव भवति प्रियवती याज्यानुवाक्ये प्रियवती इति प्रियवती याज्यानुवाक्ये भवतः याज्यानुवाक्ये इति याज्या अनुवाक्ये भवतः प्रियमेव एवैनम् समानानां करोति द्विपदा पुरोनुभाग्या द्विपदा पुरोनुभाग्या भवति पुरोनुभाग्येति पुरः अनुवाक्या भवति द्विपदः द्विपद एव द्विपद इति द्विपदः एव अवरुन्धे रुन्धे चतुष्पदा याज्या चतुष्पदेति चतुःपदाः याज्या चतुष्पदः चतुष्पद एव चतुष्पद इति चतुःपदः एव पशूनव अवरुन्धे रुन्धे देवासुराः संयत्ताः देवासुराः
संयत्तासन् संयत्ता इति संयत्ताः आसन्ते ते देवाः देवामिथः मिथो विप्रियाः विप्रिया आसन् विप्रिया इति विप्रियाः आसन्ते तेऽन्यः अन्योन्यस्मै अन्यस्मै ज्येष्ठ्याय ज्येष्ठ्याय अधिष्ठमानाः अधिष्ठमानाश्चतुर्धा चतुर्धावि चतुर्धेति चतुर्धा व्यक्रामन् अक्रामन्नग्निः अग्निर्वसुभिः वसुभिः सोमः वसुभिरिति वसुभिः सोमो रुद्रैः रुद्रैरिन्द्रः इन्द्रो मरुद्भिः मरुद्भिर्वरुणः मरुद्भिरिति मरुद्भिः वरुण आदित्यैः आदित्यैः सह स इन्द्रः इन्द्रः प्रजापतिम् प्रजापतिमुप प्रजापतिमिति प्रजापतिम् उपाधावत् अधावत्तम् तमेतया एतया संज्ञान्यायाजयत् संज्ञान्येति संज्ञान्याः अयाजयदग्नये अग्नये वसुमते वसुमते पुरोडाशम् वसुमत इति वसुमतेः पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निरमपत् अपपत् सोमाय सोमाय रुद्रवते रुद्रवते चरम् रुद्रवत इति रुद्रवते चरुमिन्द्राय इन्द्राय मरुत्वते मरुत्वते पुरोडाशम् पुरोडाशमेकादशकपालम् एकादशकपालम् वरुणाय एकादशकपालमित्येकादशकपालम् वरुणायादित्यवते आदित्यवते चरम् आदित्यवत इत्यादित्यवते चरम् ततः ततो वै वा इन्द्रम् इन्द्रम् देवाः देवा ज्येष्ठ्याय ज्येष्ठ्यायाभि समजानत अजानदयः यः समानैः समानैर्मिथः मिथो विप्रियः विप्रियः स्यात् विप्रिय इति विप्रियः स्यात् तमेतया एतया संज्ञान्यायाजयेत् संज्ञान्येति संज्ञान्याः याजयेदग्नये अग्नये वसुमते वसुमते पुरोडाशम् वसुमत इति वसुमतेः पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेत् सोमाय सोमाय रुद्रवते रुद्रवते चरम्
रुद्रवत इति रुद्रवतेः चरुमिन्द्राय इन्द्राय मरुत्वते मरुत्वते पुरोडाशम् पुरोडाशमेकादशकपालम् एकादशकपालम् वरुणाय एकादशकपालमित्येकादशकपालम् वरुणायादित्यवते आदित्यवते चरुम् आदित्यवत इत्यादित्यवतेः चरुमिन्द्रम् इन्द्रमेव एवैनम् एनम् भूतम् भूतम् ज्येष्ठ्याय ज्येष्ठ्याय समानाः समानाभिषम् सञ्जानते जानते वसिष्ठः वसिष्ठः समानानाम् भवति भवतीति भवति हिरण्यगर्भ आपः हिरण्यगर्भ इति हिरण्यगर्भः आपोह हयते यत्प्रजापते प्रजापत इति प्रजापतेः स वेद वेदपुत्रः पुत्रः पितरम् पितरगुंसः स मातरम् मातरगुंसः स सूनुः सूनुर्भुवत् भुवत्सः स भुवत् भुवत् पुनर्मघः पुनर्मघ इति पुनः मघः सद्या और्णोदन्तरिक्षम् अन्तरिक्षगुंसः स सुवः सुवः सः स विश्वाः विश्वा भुवः भुवो अभवत् अभवत्सः स आभवत् अभवदित्यभवत् उदु उद्यम् यञ्चित्रम् चित्रमिति चित्रम् स प्रत्नवत् प्रत्नवन्नवीयसा प्रत्नवदिति प्रत्नवत् नवीयसाग्ने अग्ने द्युम्नेन द्युम्नेन संयता संयतेति संयता बृहत्ततन्थ ततन्थ भानुना भानुनेति भानुना निकाव्या काव्या वेदसः वेदसः शश्वतः शश्वतस्कः कर्हस्ते हस्ते दधानः दधानो नर्याः नर्या पुरूणि पुरूणीति पुरूणि अग्निर्भुवत् भुवद्रयिपतिः रयिपतिरयीणाम् रयिपतिरिति रयिपतिः रयीणागुं सत्रा सत्रा चक्राणः चक्राणो अमृतानि अमृतानि विश्वा विश्वेति विश्वाः हिरण्यपाणिभूतये हिरण्यपाणिमिति हिरण्यपाणिम् भूतये सवितारम् सवितारमुप उपह्वये ह्वय इति ह्वये सचेत्ता चेत्ता देवता देवता पदम् पदमिति पदम् वाममद्य अद्य सवितः सवितर्वामम्
वाममो उष्वः स्वो दिवे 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 वामम् दिवे दिव इति दिवे दिवे वाममस्मभ्यम् अस्मभ्यगुंसावीः अस्मभ्यमित्यस्माभ्यम् सावीरिति सावीः वामस्य हि क्षयस्य क्षयस्य देव देवभूरेः भूरेरया अया धिया धिया वामभाजः वामभाजस्याम वामभाज इति वामभाजः श्यामेति श्याम बडित्था इत्था पर्वतानां पर्वतानां क्षेत्रं क्षेत्रं बिभर्षे बिभर्षे पृथिवी पृथिवीति पृथिवी प्रया या भूमि भूमि प्रवर्त्वति प्रवर्त्वति मह्ना मह्ना जिनोषि जिनोषि महिनी महिनीति महिनी स्तोमादस्त्वा त्वा विचारिणी विचारिणि प्रति विचारिणीति विचारिणि प्रतिष्ठोभन्ति शोभन्त्यग्निभिः अग्निभिर्यग्निभिः प्रया या वाजम् वाजन्न न हेषन्तम् पेरुम् पेरुमस्यसि अस्यस्यर्जुनी अर्जुनीत्यर्जुनी रुदोदरेण सख्या सख्या सचेय सचेययः यो माः मान नरिष्येते ऋष्येद्धर्यश्व हर्यश्व पीतः हर्यश्वेति हरि अश्व पीत इति पीतः अययः यः सोमः सोमोऽन्यधायि न्यधायस्मे न्यधायीति अधायि अस्मे तस्मै अस्मे नित्यस्मे तस्मा इन्द्रं प्रतिरमेमि प्रतिरमिति प्रतिरम् एम्यच्छ अच्छेत्यच्छ आवान्दमन्युस्त्रिबलप्रभर्मा आवान्दमन्युरित्यापान्तमन्युः त्रिबलप्रभर्माधुनिः त्रिबलप्रभर्मेति त्रिबलप्रभर्माः धुनिः शिमीवान् शिमीवान् शरुमान् शरुमागुमृजेषे शरुमानिति शरुमान् रजेषेद्रजेषे सोमा विश्वानि विश्वान्यतसा अतसा वनानि वनानि नार्वाग अर्वागिन्द्रम् इन्द्रं प्रतिमानानि प्रतिमानानि देभुः प्रतिमानानीति प्रतिमानानि देभुरिति देभुः प्रसुवानः सुवानः सोमः सोमऋतयोः ऋतयस्तिकेत ऋतयरिद्ऋतयोः चिकेतेन्द्राय इन्द्राय ब्रह्मा ब्रह्म जमदग्निः जमदग्निर्यर्चन् अर्चन्नित्यर्चन् वृषा यन्ता यन्तासि
असि शवसः शवसस्तुरस्य तुरस्यान्तः अन्तर्यच्छ यच्छ गृणते गृणते धर्त्रम् धर्त्रम् दृगुंह दृगुंहेति दृगुंह सबाधस्ते सबाध इति सबाधः ते मदम् मदम् च सुष्मयम् सुष्मयम् च ब्रह्म ब्रह्म नरः नरो ब्रह्मकृतः ब्रह्मकृतः सपर्यन् ब्रह्मकृत इति ब्रह्मकृतः सपर्यन्निति सपर्यन् अर्को वायते यत्तुरते तुरते सोमचक्षाः सोमचक्षास्तत्र सोमचक्षा इति सोमचक्षाः तत्रेत इन्द्रः इन्द्रो दधते दधते पृत्सु पृत्सु तुर्याम् पृत्स्विति पृत्सु तुर्यामिति तुर्याम् वषट्ते हे विष्णो विष्णवासः आस आकृणोमि कृणोमि तत् तन्वे मे जुषस्व जुषस्व शिबिविष्ट शिबिविष्ट हव्यम् शिबिविष्टेति शिबिविष्ट हव्यमिति हव्यम् वर्धन्तु त्वा सुष्ठुदयः सुष्ठुदयो गिरः सुष्ठुदय इति सुष्ठुदयः गिरो मे यूयम् यूयम् पाद स्वस्तिभिः स्वस्तिभिः सदा स्वस्तिभिः स्वस्तिभिः सदा न इति नः प्रदत् तत्ते ते अद्य शिबिविष्ट शिबिविष्ट नाम शिबिविष्टेति शिबिविष्ट नामार्यः आर्यः शगुंसामि शगुंसामि मयूराणि मयूराणि विद्वान् विद्वानिति विद्वान् तन्त्वा गृणामि गृणामि तवसमतवीयान् अतवीयान् क्षयन्तमस्य अस्य रजसः रजसः परागे पराग इति परागे किमिते ते विष्णो विष्णो परिचक्ष्यम् विष्णो इति विष्णो परिचक्ष्यम् भूत् परिचक्ष्यमिति परिचक्ष्यम् भूत् प्रयत् यद्ववक्षे ववक्षे शिबिविष्टः शिबिविष्टो अस्मि शिबिविष्ट इति शिबिविष्टः अस्मीत्यस्मि मा वर्पः वर्पो अस्मद् अस्मदप अपगूहः गूह एतद् एतद्यद् यदन्यरूपः अन्यरूपः समिथे अन्यरूप इत्यन्यरूपः समिथे बभूथ समिथ इति समिथे बभूथेति बभूथ अग्नेदाः दादाशुषे दाशुषे रयम् वीरवन्तम् वीरवन्तम् परिणसम् वीरवन्तमिति वीरवन्तम् परिणसमिति परिणसम् शिशिरः
न सूनुमतः सूनुमत इति सूनुमतः दानः नो अग्ने अग्ने शतिनः शतिनो दाः सहस्रिणः सहस्रिणो दुरः दुरो न वाजम् वाजज्ञश्रुत्यै श्रुत्या अपावृधि वृधीति वृधि प्राचीद्या वा पृथिवी प्राची इति प्राची द्या वा पृथिवी ब्रह्मणा द्या वा पृथिवी इति द्या वा पृथिवी ब्रह्मणा गृधि गृधि सुवः सुवर्ण न शुक्रमुषसः उषसो विदिद्युदुः दिद्युदुरिति दिद्युदुः अग्निर्दाः द्रविणम् द्रविणम् वीरपेशाः वीरपेशा अग्निः वीरपेशा इति वीरपेशाः अग्निर्षिम् ऋषयः यः सहस्रा सहस्रा सनोति सनोतीति सनोति अग्निर्दिवि दिवि हव्यमा आददान तदानाग्नेः अग्नेर्धामानि धामानि विभृता विभृता पुरुत्रा विभृते दिवि भृता पुरुत्रेति पुरुत्रा मानः नो मर्धिः मर्धिरा आतु तु भर भरेति भर घृतन्न न भूतम् भूतम् तनोः तनोररेपाः अरेपा शुचि शुचि हिरण्यम् हिरण्यमिति हिरण्यम् तत्ते ते रुक्मः रुक्मो न रोचत रोचत स्वधावः स्वधाव इति स्वधावः उभे दुश्चन्द्र उभे इत्युभे सुश्चन्द्र सर्पिषः सुश्चन्द्रेति सुचन्द्र सर्पिषो दर्वी दर्वी श्रीणीषे दर्वी इति दर्वी श्रीणीष आसनी आसनीत्यासनी उदो नः उदो इत्युदो न उदे उत्पुपूर्याः पुपूर्या उक्थेषु उक्थेषु शवसः शवसस्पतेः पदलिशम् इषग्रस्तोत्रभ्यः स्तोत्रभ्यः स्तोत्रभ्य इति स्तोत्रेभ्यः आभर भरेति भर वायो शतम् वायो इति वायोः शतगुं हरिणाम् हरिणाम् युवस्व युवस्व पोष्याणाम् पोष्याणामिति पोष्याणाम् उत वाते ते सहस्रिणः सहस्रिणो रथः रथ आयातु यातु पाजसा पाजसेति पाजसा प्रयाभिः याभिर्यासि यासि दाश्वागुंसम् दाश्वागुंसमच्छ अच्छा नियुद्भिः नियुद्भिर्वायो नियुद्भिरिति नियुद्भिः वायविष्टये विष्टये दुरोणे दुरोण इति दुहोणे निनः नो रये रयिगुं सुभोजसा
सुभोज संयुवा सुभोज समिति सुभोजसं युवेह इहनि निवीरवते वीरवद्गव्यम् वीरवदिति वीरवते गव्यमश्रियम् अश्रियम् च राधः राध इति राधः रेवतीर्णः नः सधमादः सधमाद इन्द्रेः सधमाद इति सधमादः इन्द्रे सन्तु सन्तु दुविवाजाः दुविवाजा इति दुविवाजाः क्षुमन्तो याभिः याभिर्मदेम मदेमेति मदेम रेवानु इद्रेवतः रेवतः स्तोता स्तोता स्यात् स्यात्त्वावतः त्वावतो मघोनः त्वावत इति त्वावतः मघोन इति मघोनः प्रेते इदु हरिवः हरिवः श्रुतस्य हरिव इति हरिवः श्रुतस्येति श्रुतस्य विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवि प्रचक्षुरागतम् तद्विप्रासो विपन्यवो जागृवादं सस्तमिन्धते विष्णोर्यत्परमं पदम् अनन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्ति सर्वस्य चित्ते सर्वमेव तेनाप्नोति सर्वं जयति श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्। Oh